ध्रुव उवाच यो अन्धप्रवेश्य मम वाचम् इमां प्रसुप्तां सञ्जीवयत्तखिलशक्तिधरस्वधाम्ना अन्यां सहस्रचरणश्रवणद्वगादीन् प्राणान्नमो भगवते पुरुषाय तुभ्यम् एकस्त्वम् एव भगवन् इदम् आत्मशक्तिया मायाख्ययोर्गुणया महदाद्यशेषम् सृष्ट्वानुविश्य पुरुषस्तद् असद्गुणेषु नानेव दारुषु विभावसुवद्विभासि त्वद्दत्तया वयुनयेतम् अचष्ट विश्वं सुप्तप्रबुद्ध इव नाथ भवत्प्रपन्नः तस्य अपवर्ग्य शरणं तव पादमूलम् विस्मर्यते कृतविता कथम् आर्तबन्धो नूनं विमुष्टमतयस्तव मायया ते ये त्वामभवाप्यय विमोक्षणम् अन्यहेतोः अर्चन्ति कल्पकतरुं गुणपोपभोग्यम् इच्छन्ति यत्स्पर्शजं निरयेऽपि नृणाम् या निवृत्तिस्तनुभृतां तव पादपद्म ध्यानाद्भवज्जनकथाश्रवणेन वा स्यात् सा ब्रह्मणि स्वमहिमनि अपि नातमाभूत् किं तु अन्तकाशी लुलिलात् पततां विमानात् भक्तिं मुहुः प्रवहतां त्वयि मे प्रसङ्गो भूयाद् अनन्तमहताम् अमलाशयानां येन अञ्जस उल्बणम् उरुव्यसनं भवाब्धिं नेष्ये भवद्गुणकथामृतपानमत्तः तेन स्मरन्ति अतितरां प्रियमीश मध्यं ये चान्वदः सुतसुहृत् गृहवित्तधाराः ये त्वब्जनाभ भवदीयपदारविन्द सौगन्ध्यलुब्धहृदयेषु कृतप्रसङ्गाः त्र्यङ्गनः द्विज सरीसृप देवदैत्य मत्यादिभिः परिचितं सद् असद् विशेषं रूपं स्तविष्टम् अजते महदाद्यनेकं नातः परं परमवेद्मि न यत्र वादः कल्पान्त एतत् अखिलं जडरेण गृह्णन् शेते पुमान् स्वदृग् अनन्तसकसततङ्गे यन्नाभिसिन्धुरुह काञ्चन लोकपद्म गर्भेद्युमान् भगवते प्रणतोऽस्मि तस्मै त्वं नित्यमुक्तपरिशुद्धविबुद्ध आत्मा कूटस्थ आदिपुरुषो भगवान् स्त्रियधीशः यद्बुद्ध्यवस्थितिम् अखण्डितया स्वदृष्टया दृष्टा स्थिताव अतिमको व्यतिरिक्त आसे यस्मिन् विरुद्धकतयो हि अनीशं पतन्ति विद्यादयो विविधशक्त्या अनुपूर्व्यात् तद्ब्रह्म विश्वभवम् एकम् अनन्तमाद्यम् आनन्दमात्रम् अविकारम् अहं प्रपद्ये सत्याशिषो हि भगवंस तव पादपद्मम् आशिष तथानुभजतः पुरुषार्थमूर्तेः अप्येवमर्य भगवान् परिपाति दीनान् वाशेव वत्सकम् अनुग्रह कातरोऽस्मान्।